करोमि त्वत्पूजां सपदि सुखदो मे भव विभो। विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति। पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम्। अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो। करोमि त्वत्पूजां सपदि सुखदो मे भव विभो। विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति। पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम्। अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो। करोमि त्वत्पूजां सपदि सुखदो मे भव विभो। विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति। पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम्। अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो। करोमि त्वत्पूजां सपदि सुखदो मे भव विभो। विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति। पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम्। अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो। करोमि त्वत्पूजां सपदि सुखदो मे भव विभो। विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति। पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम्। अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो। करोमि त्वत्पूजां सपदि सुखदो मे भव विभो। विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति। पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम्। अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो। करोमि त्वत्पूजां सपदि सुखदो मे भव विभो। विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति। पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम्। अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो। करोमि त्वत्पूजां सपदि सुखदो मे भव विभो। विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति। पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम्। अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो। करोमि त्वत्पूजां सपदि सुखदो मे भव विभो। विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति। पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम्। अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो। करोमि त्वत्पूजां सपदि सुखदो मे भव विभो। विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति। पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम्। अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो।
करोमि त्वत्पूजां सपदि सुखदो मे भव विभो विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम् अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो करोमि त्वत्पूजां सपदि सुखदो मे भव विभो विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम् अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो।